ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यवहुतोत ऋषभे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः। या तैषुः शिवतमा शिवं बभूवते तनुः। शिवाशरव्या या तवदया नो रुद्रमृडया। या ते रुद्रशिवा तनूरघोरा पापकाशिनी। तया नस्तनुभाषन्तमया गिरिशन्ता विचाकशी। यामिषुं गिरिशन्तहस्ते बिभर्षस्तवे। शिवां गिरिप्रदां कुरु माहितुं श्रीपुरुषं जगत्। शिवेन वचसा त्वा गिरिशाच्चावदामसि। यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत्। अद्य गोचरति भक्ता प्रथमो दैव्योऽभिषक्। अहीयुश्च सर्वान् जम्बयन् सर्वाश्च यातु धान्यः। असौ यस्ताभ्रो अर्णतु तवृत्सु मङ्गलः। ये चेमागुं रुद्रा अभितो दिक्षु श्रुता सहस्रशो वैशागुंहेन हीमहे। असौ यो वसस्पति नीलग्रीवो विलोहितः। उतैनं गोपा अदुषन्नदुषन्नुदहार्यः। उतैनं विश्वाभूतादिशदृष्टो मृडयातिनः। नमो वसु नीलग्रीवाय सहस्राक्षाय कीर्तिषे। अथो ये अस्य सत्त्वानोऽहं तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्तमुभयोरान्ययोषाम्। याश्च ते हस्तनिषभपराता भगवो वप। अवतत्य तनुस्वगं सहस्राक्षसे। निशीर्य शल्यानामुका शिवो नः सुमना भव। विर्जन्मनप्रपर्णिनो विशर्यो बाणवागुमुत। अनेशन्नस्येषवः पुरस्य निशङ्गतिः। या ते हेतिर्मीदुष्टमहस्ते बभूवते तनुः। तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा। नमस्ते अस्त्वायुधाय नागताय विष्णवे। उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने। परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अथो यशिस्तभारे अस्मन्निदेहितम्। नमो हिरण्यवाहवे सेनान्ये दिशां च पतये। नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये। नमो नमः सस्पिञ्जराय तुषीमते पतीनां पतये। नमो नमो बभ्युषाय व्याधिनेन्नानां पतये। नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये। नमो नमो भवस्य हेते जगतां पतये। नमो नमो रुद्राय तथा विने क्षेत्राणां पतये। नमो नमः सूताय हन्त्याय वनानां पतये। नमो नमो रोहिताय स्थपतये वृक्षाणां पतये। नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये। नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये। नमो नमः उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये। नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः। नमः सहमानाय व्याधिनीनां पतये। नमो नमः ककुभाय निषङ्गिरे सेनानां पतये। नमो नमो निषङ्गिन इषुधिमते तस्कराणां पतये। नमो नमो वञ्चने परिवञ्चते स्थायूनां पतये। नमो नमो निषेदवे परिचरायारण्यानां पतये। नमो नमः स्विकाविभ्यो जिघातुं सद्यो मुष्णतां पतये। नमो नमोऽस्तिमद्भ्यो नक्तं चरद्य प्रकृन्तानां पतये। नमो नमः पुष्णीशिवे गिरिचराय कुरुञ्चानां पतये। नमो नमः इषुमद्भ्यो जन्भाविभ्यश्च वो नमो नमः आसन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः। नम आभ्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उग्राभ्यस्त्रगुंहतीभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो
विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमः सेनाभ्यश्च वो नमो नमः शत्रुभ्यः संग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकालेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्ठेभ्यो निषादेभ्यश्च वो नमो नमः इषुकृभ्यो रन्ध्वकृभ्यश्च वो नमो नमो मृगयुभ्यश्वनिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिभिष्टाय च नमो भीभुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्र्याय च शीघ्र्याय च नमः पूर्व्याय चावस्वन्याय च नमः श्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापकल्पाय च नमो जगन्याय च बुद्धियाय च नमः सोऽभ्याय च प्रणिसर्याय च नमो याव्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशुरथाय च नमः शूराय चावभिन्दते च नमो वर्मिणे च वरूतिने च नमो बिल्विने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो दुष्णवे च प्रभृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे च शुभिमते च नमस्तीक्ष्णेश्वरे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च दीप्याय च नमः सूत्याय च सरस्याय च नमो नाट्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च अवर्ष्याय च नमो मेध्याय च विद्युत्याय च नमः इन्द्रियाय च तप्याय च नमो वाक्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमः स्थाम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृषेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च कूर्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आधार्याय च लाद्याय च नमः षष्ट्याय च भेयाय च नमः सिकत्याय च प्रभात्याय च नमः हिरण्याय च प्रपथ्याय च नमः किकुंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्त्रये च नमो गोष्ठ्याय च गृह्याय च नमः कल्प्याय च केत्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेष्ट्याय च नमः पागुंसव्याय च रजस्याय च नमः
वैश्याय च हरिद्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्याय च नमः पर्याय च पर्णशक्त्याय च नमो पगुरमाणाय चाभिर्नते च नमः आखिरते च प्रखिलते च नमो भक्तिरितेभ्यो देवानागं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः द्रावेनन्दसस्पते दरिद्रन्नीललोहिता येषां पुरुषाणामेषां पशूनां मा भेर्मा रोमो येषां किञ्चनाममत् या ते रुद्रशिवा तनु शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागं रुद्राय तमसे कपर्दिने शयद्वीराय प्रबलामहे मतिम् यथा नश्यमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्नदातुरम् मृडालो रुद्रोतनो मयस्कृतिक्षयद्वीराय नमसा विधेमते यच्छञ्चयोश्च मनुरायजे पिता तदस्यामतमरुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकं मानमुक्षन्तमुतमानमुक्षितम् मानो वदेत् पितरं मोदमातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोके तनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान् मानो रुद्रभामितो वदीर्हविष्मन्तो नमसा विधेमते आराते गोग्न उत पूरुषग्ने क्षयद्वीराय सुन्नमस्मेते अस्तु रक्षाजनो अधिजदेव भ्रूम्यथा च नः शर्म यच्छत् विवर्हाः सुभिश्रुतं कर्तसदं युवानं मृगन्न भीममुपहत्नुमुग्रम् मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः परिणो रुद्रस्य हेतिर्वृणत्तु परित्वेषस्य दुर्मतिरघायोः अवस्त्रियामभवद्यस्तनुष्वमीन्द्रस्तोकाय तनयाय मृडया वीरुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्यं वसान आचर पिनाकं विप्रदागहि विकिरितविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रकुम्भेतयोन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृति सहस्राणि सहस्रशो ये रुद्राभिभूम्याम् तेषां सहस्रयोजने वदन्वानि तन्मसि अस्मिन् महत्यन्तमेऽन्तरिक्षे भवानि नीलग्रीवाश्रुतिकण्ठा शर्वा अधः क्षमाचराः नीलग्रीवाश्रुतिकण्ठादिवकुं रुद्रा उपश्रिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासत्त्वपर्दिनः ये अन्येषु विविद्यन्ति पात्रेषु पिबतो जनान् ये पतां प्रतिरक्षय ऐलभृदाय व्युलः ये तीर्थानि प्रचलन्ति सुखावन्तो निषङ्गिणः य एतावन्तस्य भूयागुंसस्य दिशो रुद्राविदस्तिरे तेषां सहस्रयोजने वतन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिवि येषामन्नं वातो वर्षमिषभस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वास्तेभ्यो नमस्ते नो प्रणयन्तु तेयं विश्वो यश्च नो द्वेषितं भोजम्भे ददामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्
उर्वारुकमिव बन्धनान् मृत्योन्मुक्षीयमामृतात् अस्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिगताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे शीतं च मे द्रपुश्च मे श्यामं च मे लोहं च मे अग्निश्च महापश्च मे विरुधश्च मौषधयश्च मे कृष्णपच्चं च मे अभिपृष्टपच्चं च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्ताम् वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च मयेवश्च मयितिश्च मे गतिश्च मे अग्निश्च मे इन्द्रश्च मे ॐ शान्ति शान्ति शान्तिः। ॐ लं पृथ्वीतत्त्वात्मने श्रीरुद्रदेवताभ्यो नमः। गन्धं परिकल्पयामि। ॐ हं आकाशतत्त्वात्मने श्रीरुद्रदेवताभ्यो नमः। पुष्पाणि परिकल्पयामि। ॐ यं वायुतत्त्वात्मने श्रीरुद्रदेवताभ्यो नमः। धूपं परिकल्पयामि। वायुतत्त्वात्मने श्रीरुद्रदेवताभ्यो नमः। धूपं परिकल्पयामि। ॐ रं अग्नितत्त्वात्मने श्रीरुद्रदेवताभ्यो नमः। दीपं परिकल्पयामि। ॐ वं अमृततत्त्वात्मने श्रीरुद्रदेवताभ्यो नमः। नैवेद्यं परिकल्पयामि। ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। कृतं वा सत्येन परिषिञ्चयामि। अमृतमस्तु अमृतोपस्तरणमसि स्वाहा। ॐ प्राणाय स्वाहा। ॐ अपानाय स्वाहा। ॐ व्यानाय स्वाहा। ॐ उदानाय स्वाहा। ॐ समानाय स्वाहा। मध्ये मध्ये पानीयं समर्पयामि। हस्तौ प्रक्षालयामि। पादौ प्रक्षालयामि। मुखे शुद्ध आचमनीयं समर्पयामि। उत्तरापोषणं समर्पयामि। ॐ सं सर्वतत्त्वात्मने श्रीरुद्रदेवताभ्यो नमः। सर्वोपचारपूजां समर्पयामि।